संज्ञास्थाने प्रयुक्ताः ये शब्दास्ते सर्वनामकाः तेषां रूपाणि विज्ञाय संस्कृतं बोध्यते सदा। नमो नमः। प्रिय छात्राः, अद्य वयम् अष्टम कक्षायाः दीपकमिति पाठ्यपुस्तकस्य परिशिष्टं द्वितीय इत्यस्य शब्दरूपाणि इति पाठं पठामः। पूर्वपाठेषु वयं संज्ञाशब्दानां रूपाणि पठितवन्तः। अद्य वयं नूतनं विषयं सर्वनाम शब्दरूपाणि पठिष्यामः। छात्राः, किं भवन्तः जानन्ति यत् रामः, बालिका, पुस्तकम् एते कीदृशाः शब्दाः? उत्तमम्। एते संज्ञाशब्दाः नामशब्दाः वा सन्ति। किं भवन्तः संज्ञाशब्दरूपाणि जानन्ति? उत्तमम्। छात्राः, यदि भवन्तः संज्ञाशब्दरूपाणि जानन्ति तर्हि एतदपि जानन्ति एव यत् संज्ञाशब्दरूपाणां भिन्नाः भिन्नाः केचन प्रकाराः भवन्ति। अस्तु, एकवारं तेषां पुनरावृत्तिं कुर्मः। अन्तिम वर्णभेदेन अजन्ताः, हलन्ताः चेति प्रकारद्वयम्। पुनश्च लिङ्गभेदेन पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग इति प्रकारत्रयम्। एवमेव वचनभेदेनापि एकवचन, द्विवचन, बहुवचन इत्यपि प्रकारत्रयम्। पुनश्च कस्यचित् एकस्य शब्दस्य सप्तषु विभक्तिषु रूपाणि भवन्ति। संबोधने तु प्रथमा एव विभक्तिः भवति इत्यपि वयं जानीमः एव। अतः वर्णभेदेन शब्दाः अजन्ताः येषाम् अन्ते अच् अर्थात् स्वरवर्णाः ते अजन्ताः, यथा देव, माला इत्यादयः भवन्ति। तथैव हलन्ताः येषाम् अन्ते हल् अर्थात् व्यञ्जनवर्णाः ते हलन्ताः, यथा इदम्, अदस्, यत् इत्यादयः। मन्ये स्मृतवन्तः भवन्तः। अस्तु, तर्हि अधुना वदन्तु कति लिङ्गानि भवन्ति? उत्तमम्। संस्कृतभाषायां त्रीणि लिङ्गानि भवन्ति। सामान्यतः पुरुषवाचकः शब्दः पुल्लिङ्गः, स्त्रीवाचकः शब्दः स्त्रीलिङ्गः, नपुंसकवाचकः शब्दः नपुंसकलिङ्गः भवति। अतः लिङ्गानुसारमपि शब्दस्य रूपपरिवर्तनं भवति। एवमेव वचनानि कति भवन्ति? वदन्तु। शोभनं। संस्कृतभाषायां त्रीणि वचनानि भवन्ति। एकस्य कृते एकवचनं, द्वयोः कृते द्विवचनं, तिसॄणां बहुनां वा कृते बहुवचनं भवति। अतः वचनानुसारेण शब्दस्य रूपपरिवर्तनं भवति। अधुना वदन्तु संस्कृतभाषायां कति विभक्तयः भवन्ति? उत्तमम्। संस्कृतभाषायां सप्तविभक्तयः भवन्ति। प्रथमा विभक्तितः सप्तमी विभक्ति पर्यन्तं। संज्ञाशब्देषु संबोधने प्रथमा विभक्तिः एव भवति। परञ्च सर्वनामशब्देषु संबोधन विभक्तिः न भवति। अतः विभक्त्यनुसारमपि रूपाणि भवन्ति। यथा संज्ञाशब्दाः तेषां रूपाणि च भवन्ति, तथैव सर्वनामशब्दाः तेषां रूपाणि अपि भवन्ति। छात्राः, किं भवन्तः जानन्ति यत् सर्वनामशब्दाः के भवन्ति? अस्तु, चिन्तां मास्तु, अहं बोधयामि। आगच्छन्तु छात्राः, उदाहरणैः जानीमः। बालकः अत्र अस्ति, अयम् अत्र पठति। रामः लघुः, बालः, सः दुग्धं पिबति। श्यामा क्रीडति, एषा क्रीडित्वा गृहं गमिष्यति। नदी प्रवहति, इयम् अस्मभ्यं जलं ददाति।
एतेषु वाक्येषु यदि वयं कस्यचित् संज्ञा शब्दस्य प्रयोगम् एकस्मिन् वाक्ये कुर्मः, पुनः तस्यैव विषये द्वितीयं वाक्यं वक्तव्यं भवति, तर्हि किं पुनः पुनः तस्यैव संज्ञा शब्दस्य प्रयोगं कुर्मः वा, अथवा तस्यैव संज्ञा शब्दस्य पुनः प्रयोगः शोभते वा? न, नैव। तर्हि किं वदामः? छात्राः ध्यानेन पश्यन्तु, भाषायाम् एक एव शब्दः पुनः पुनः प्रयोगेण न शोभते, न रोचते, जामिता च भवति। अतः उपर्युक्तेषु वाक्येषु बालक, राम इत्यादीनां संज्ञा शब्दानां स्थाने तदनुरूपम् अयं, सः इत्यादयः सर्वनाम शब्दाः प्रयुज्यन्ते। एवं प्रकारेण भाषा सुंदरी, संक्षिप्ता, प्रभावशालिनी च भवति। अतः संज्ञायाः स्थाने यः शब्दः प्रयुज्यते सः सर्वनाम शब्दः भवति। संज्ञा शब्दः नाम वदति, सर्वनाम शब्दः तस्य स्थाने आगच्छति। वस्तुतः सर्वनाम इत्यस्य शाब्दिकः अर्थः एव अस्ति सर्वेषां नामानि इति। अवगतं भवद्भिः? शोभनं। रामः शिक्षकः अस्ति, भवान् शिक्षकः अस्ति। अत्र कः शिक्षकः अस्ति इति प्रश्नं पृच्छामः, तर्हि किम् उत्तरम् आगच्छति? रामः अथवा भवान्। अतः रामः एव भवान्, भवान् एव रामः इति द्वयोः अर्थः एक एव। रामः संज्ञा शब्दः, भवान् सर्वनाम शब्दः। अत्र भवत् शब्दः आदरार्थे प्रयुक्तः भवति। आगच्छन्तु वयं सर्वाणि भवत् शब्दरूपाणि वाक्यप्रयोगैः पठामः। शिक्षकः पुस्तकं पठति, भवान् पुस्तकं पठति। अत्रापि शिक्षकः पुस्तकं पठति इति वाक्यस्य यः अर्थः तदेव अर्थः भवान् पुस्तकं पठति इति वाक्यस्य अस्ति। यतोहि शिक्षकः इति संज्ञा शब्दस्य स्थाने एव प्रयुक्तः भवान् इति सर्वनाम शब्दः। आगच्छन्तु छात्राः, पुनः एकवारं प्रश्नोत्तर माध्यमेन जानीमः, कः पुस्तकं पठति? शिक्षकः, भवान् पुस्तकं पठति, अथवा भवान् शिक्षकः पुस्तकं पठति। द्वौ अपि एकः एव। पदपरिचयेन अवगच्छामः। अत्र शिक्षकः कर्तृपदं, पुस्तकम् इति कर्मपदं, पठति इति क्रियापदम् अस्ति। तथैव शिक्षकः इति संज्ञा शब्दस्य स्थाने आदरार्थे भवत् सर्वनाम शब्दस्य प्रयोगं कुर्मः। कारकपदे संज्ञापदानि सर्वनामपदानि वा भवन्ति इति भवद्भिः ज्ञातम् एव। पश्यन्तु छात्राः, अत्र भवान् पुस्तकं पठति इति च शब्दत्रयम् अपि परस्परं सम्बद्धम् अस्ति। त्रिषु शब्देषु किं वचनं जानन्ति वा? उत्तमं। शब्दत्रयेपि एकवचनम् अस्ति। एवं कथं? यतोहि शब्दत्रये अपि एकत्वं विवक्षितम् अस्ति, अतः एव तत्र एकवचनस्य प्रयोगः कृतः। इतोपि एकं वाक्यं पठामः। शिक्षकौ पुस्तकं पठतः, भवन्तौ पुस्तकं पठतः। कौ पुस्तकं पठतः? शिक्षकौ, भवन्तौ पुस्तकं पठतः। अत्र भवन्तः पश्यन्तु, संज्ञा शब्दः शिक्षकौ इति प्रथमा विभक्तेः द्विवचन रूपम् अस्ति। अतः तस्य स्थाने प्रथमा द्विवचनस्य सर्वनाम शब्दः भवन्तौ इति भविष्यति। आगच्छन्तु किञ्चित् इतोपि जानीमः। भवान् पुस्तकं पठति, भवन्तौ पुस्तकं पठतः।
अत्र कः भेदः? पश्यन्तु, अत्र भवान् इति एकवचनम् अस्ति, पठति इत्यपि एकवचनम् अस्ति, तथैव भवन्तौ इति द्विवचनम् अस्ति, पठतः इत्यपि द्विवचनम् अस्ति। एवमेव बहुवचने भवति शिक्षकाः पुस्तकं पठन्ति, भवन्तः पुस्तकं पठन्ति। के पुस्तकं पठन्ति? शिक्षकाः, भवन्तः वा पुस्तकं पठन्ति। अतः भवान्, भवन्तौ, भवन्तः एतानि रूपाणि प्रथमा विभक्तौ त्रिषु वचनेषु च भवन्ति। छात्राः, एवमेव ध्यानेन पश्यन्तु, पूर्वं संज्ञा शब्दयुक्तानि पश्चात् सर्वनाम शब्दयुक्तानि वाक्यानि दत्तानि सन्ति। तानि पठित्वा क्रमशः विभक्ति वचनानुसारं रूपाणि अवगच्छामः। द्वितीया विभक्तिं पठामः। छात्रः शिक्षकं पृच्छति, छात्रः भवन्तं पृच्छति, छात्रः शिक्षकौ पृच्छति, छात्रः भवन्तौ पृच्छति, छात्रः शिक्षकान् पृच्छति, छात्रः भवतः पृच्छति। छात्राः, ध्यानेन दृष्ट्वा वदन्तु यत् अत्र त्रिषु अपि वाक्येषु द्वितीया विभक्तेः संज्ञाशब्दाः के सन्ति? उत्तमम्। शिक्षकं, शिक्षकौ, शिक्षकान्, एते संज्ञाशब्दाः सन्ति। पुनः पश्यन्तु, वदन्तु च शिक्षकं, शिक्षकौ, शिक्षकान्। एतेषां संज्ञाशब्दानां स्थाने के शब्दाः प्रयुक्ताः? के च ते? अत्युत्तमम्। एतेषां संज्ञाशब्दानां स्थाने ये सर्वनामशब्दाः प्रयुक्ताः ते सन्ति भवन्तं, भवन्तौ, भवतः। इदानीम् अहं वचनानुसारं पूर्वं संज्ञाशब्दम् अनन्तरं तस्य कृते प्रयुक्तं सर्वनामशब्दं च वदिष्यामि। एकवचने शिक्षकं, भवन्तं, द्विवचने शिक्षकौ, भवन्तौ, बहुवचने शिक्षकान्, भवतः। अतः भवन्तं, भवन्तौ, भवतः द्वितीया विभक्तेः त्रिषु वचनेषु रूपाणि भवन्ति। मन्ये अवगतं भवद्भिः। अग्रे अहं वदामि, भवन्तः अपि मया सह ध्यानेन वाक्यानि पश्यन्तु, शृण्वन्तु, मनसि पठन्तु, अनुवदन्तु च। तृतीया विभक्तिः, छात्रः शिक्षकेन सह गच्छति, छात्रः भवता सह गच्छति, छात्रः शिक्षकाभ्यां सह गच्छति, छात्रः भवद्भ्यां सह गच्छति, छात्रः शिक्षकैः सह गच्छति, छात्रः भवद्भिः सह गच्छति। अत्र अपि पूर्ववत् पश्यन्तु छात्राः। छात्रः केन सह गच्छति? छात्रः शिक्षकेन भवता वा सह गच्छति। शिक्षकेन, शिक्षकाभ्यां, शिक्षकैः इति संज्ञाशब्दानां स्थाने तदनुरूपं सर्वनामशब्दानां भवता, भवद्भ्यां, भवद्भिः तृतीया विभक्तेः रूपाणि भवन्ति। छात्राः पुनः चतुर्थी विभक्तेः वाक्यत्रयं पठामः, अवगच्छामः च। चतुर्थी विभक्तिः, छात्रः शिक्षकाय पुस्तकं ददाति, छात्रः भवते पुस्तकं ददाति, छात्रः शिक्षकाभ्यां पुस्तकं ददाति, छात्रः भवद्भ्यां पुस्तकं ददाति, छात्रः शिक्षकेभ्यः पुस्तकं ददाति, छात्रः भवद्भ्यः पुस्तकं ददाति। शिक्षकाय, शिक्षकाभ्यां, शिक्षकेभ्यः
इति संज्ञा शब्दानां स्थाने तदनुसारं सर्वनाम शब्दानां भवते भवद्भ्यां भवद्भ्यः इति चतुर्थी विभक्तेः रूपाणि भवन्ति। छात्राः एवमेव पंचमी विभक्ति है। छात्रः शिक्षकात् भयं न अनुभवति। छात्रः भवतः भयं न अनुभवति। छात्रः शिक्षकाभ्यां भयं न अनुभवति। छात्रः भवद्भ्यां भयं न अनुभवति। छात्रः शिक्षकेभ्यः भयं न अनुभवति। छात्रः भवद्भ्यः भयं न अनुभवति। शिक्षकात् शिक्षकाभ्यां शिक्षकेभ्यः इति संज्ञा शब्दानां स्थाने तदनुरूपं सर्वनाम शब्दानां भवतः भवद्भ्यां भवद्भ्यः एतानि रूपाणि पंचमी विभक्तौ त्रिषु वचनेषु च भवन्ति। इतः परं षष्ठी विभक्तिं पठामः। षष्ठी विभक्तिः शिक्षकस्य पुस्तकम् अस्ति। भवतः पुस्तकम् अस्ति। शिक्षकयोः पुस्तकम् अस्ति। भवतोः पुस्तकम् अस्ति। शिक्षकानां पुस्तकम् अस्ति। भवतां पुस्तकम् अस्ति। शिक्षकस्य शिक्षकयोः शिक्षकानां संज्ञा शब्दानां स्थाने तदनुगुणं सर्वनाम शब्दानां भवतः भवतोः भवताम् एतानि रूपाणि षष्ठी विभक्तौ त्रिषु वचनेषु च भवन्ति। आगच्छन्तु छात्राः, पश्यन्तु। सप्तमी विभक्तिः छात्रः शिक्षके विश्वासं करोति। छात्रः भवति विश्वासं करोति। छात्रः शिक्षकयोः विश्वासं करोति। छात्रः भवतोः विश्वासं करोति। छात्रः शिक्षकेषु विश्वासं करोति। छात्रः भवत्सु विश्वासं करोति। शिक्षके शिक्षकयोः शिक्षकेषु संज्ञा शब्दानां स्थाने तदनुसारं सर्वनाम शब्दानां भवति भवतोः भवत्सु एतानि रूपाणि सप्तमी विभक्तौ त्रिषु वचनेषु च भवन्ति। बहुशोभनं भवन्तः उत्तमतया शृण्वन्तः पठन्तः वदन्तः अवगच्छन्तः च सन्ति। अधुना अहं वचन विभक्त्यनुसारं सर्वाणि रूपाणि वदामि। भवन्तः ध्यानपूर्वकं श्रुत्वा अनुवदन्तु। तकारान्त पुल्लिंग भवत् शब्दः। भवान् भवन्तौ भवन्तः प्रथमा। भवन्तं भवन्तौ भवतः द्वितीया। भवता भवद्भ्यां भवद्भिः तृतीया। भवते भवद्भ्यां भवद्भ्यः चतुर्थी। भवतः भवद्भ्यां भवद्भ्यः पंचमी। भवतः भवतोः भवतां षष्ठी। भवती भवतोः भवत्सु सप्तमी। बालकाः अद्य वयं भवत् शब्दस्य रूपाणि वाक्यप्रयोगैः पठितवन्तः। तथैव भवन्तः नूतनानि यत् इदं कीदृश इत्यादीनि सर्वनाम शब्दरूपाणि अपि पठन्तु स्मरन्तु च। शब्दरूपाणि यदा अभ्यासेन कंठस्थानि भविष्यन्ति तदा संस्कृत भाषा अतीव सरला भविष्यति। पुनः मिलामः। धन्यवादाः। संस्कृतं सरलं संस्कृतं रमणीयम्।